श्रोतारः नमस्कारः। प्रतिसप्ताहं प्रसार्यमाणस्य संस्कृत साप्ताहिक कार्यक्रमस्य नवीनम् अंकम् आदाय अद्य भवतीनां च मनोरञ्जनाय उपस्थितोऽहं कार्यक्रम प्रस्तोता पुरुषोत्तम शर्मा। सुहृद्वराः श्रोतारः, कोविड-19 महामारीं विरुध्य अस्माकं राष्ट्रम् एकीभूय युध्यति। भवन्तोऽपि अस्माभिः सह सरल सुरक्षोपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं धारयन्तु, सामाजिक दूरतां परिपालयन्तु, नियमितान्तराले हस्तौ प्रक्षालयन्तु। भो सहृदयाः, हिमालयात् कन्याकुमारीं यावत् प्रसृतमस्माकं राष्ट्रम् ऐक्यभावनया विश्वपटले भारताभिधानेन प्रसिद्धं वर्तते। कालक्रमेण विभक्ते सत्यपि भारते ऐक्यं स्थापयितुं येन विदुषा सर्वात्मना प्रयतितं तस्मै सरदार पटेलाय प्रणतिपुरस्सरं वन्दनानि समर्प्य आत्मानं धन्यं मन्यामहे। अस्माभिरपि ऐक्यभावनायै सर्वदा सर्वथा सर्वात्मना च प्रयतितव्यम्। अथर्ववेदात् ऐक्यमन्त्रमादाय सुभाषितमेकं प्रस्तौति अद्य मम सहयोगिनी साधना शर्मा। शृण्मस्तावत् सुभाषितम्। भद्रं इच्छन्तः ऋषयः स्वर्विदः तपोदीक्षाम् उपसेदुः अग्रे ततो बलम् ओजश्च जातम् तदस्मै देवा उपसंनमन्तु। आत्मज्ञानी ऋषियों के द्वारा जगत कल्याण की इच्छा संजोई गई। सृष्टि के आरंभ में उन्होंने दीक्षा लेकर तप किया, उससे राष्ट्र निर्माण हुआ। तदनंतर राष्ट्रीय बल और ओज भी प्रकट हुआ। इसलिए हम सभी राष्ट्र के सामने नतमस्तक होकर इसकी सेवा करें। राष्ट्रोन्नतिबोधकोऽयं श्लोकः कर्तव्याकर्तव्यमपि बोधयति। अयमेव विचारः मनसि निधाय अस्माभिः राष्ट्रोन्नत्यै विश्वकल्याणाय च ऐक्यभावना समुन्नयनीया। प्रियाः सुहृदाः, विशिष्टोऽयं दिवसः आदिकाव्यप्रणेतुः महर्षि वाल्मीकेः जयन्ती अद्य सर्वत्र परिपाल्यते। अद्यतने प्रसंगे यमुनाचार्य विरचितस्य श्रीरामचन्द्र प्रेमाष्टकस्य प्रस्तुतिं विदधाति मम सहयोगी दिव्यानंद झा। दशरथ कुलदीपो मेयबाहु प्रतापो दशवदन सकोपः क्षालिताशीर्षपापः त्रितसुररिपुतापो नन्दितानेकभूपो विगततिमिरपङ्को रामचन्द्र सहायः श्यामाम्बुदाभमरविन्दविशालनेत्रम् बन्धूकपुष्पसदृशाधरपाणिपादम् सीतासहायमुदितं धृतचापबाणम् रामं नमामि शिरसा रमणीयवेषम्। मित्राणि, श्रीराम प्रेमाष्टकम् आकर्ण्य आत्मानं धन्यं मन्ये। इदानीं नानाविधं साप्ताहिकं जागतिकं वृत्तान्तं प्रस्तूयते मम सहयोगिन्या लतया। राष्ट्रम् अद्य लौहपुरुषस्य सरदार वल्लभभाई पटेलस्य जयन्ती परिपाल्यते। एकता दिवसत्वेन दिनांकोऽयं परिपालयामो वयम्। अत्रावसरे गुजरातस्य केवडिया क्षेत्रे समनुष्ठीयमाने एकता दिवस कार्यक्रमे प्रधानमन्त्रिणः सहभागस्य कार्यक्रमो विद्यते।
बिहारे बुधवासरे सम्पन्नं प्रथमचरणात्मकं मतदानं कोरोना विभीषिका कालेऽपि राज्ये 53 परिमितं मतदानानि सञ्जातानि। महामारीम् आलक्ष्य मतदानकेन्द्रेषु निर्वाचनायोगेन प्रकल्पिताः आसन् व्यापक प्रबन्धाः। प्रधानमन्त्री नरेन्द्र मोदी प्रधानमन्त्री स्वनिधि योजनान्तर्गतं उत्तरप्रदेशीयैः लाभार्थिभिः साकं संवादं समाचरत्। सममेव तेन सतर्क भारतं समृद्ध भारतम् इति विषयमवलम्ब्य दृश्य श्रव्य परान्तर्जालीय माध्यमेन एकं राष्ट्रिय सम्मेलनमपि सम्बोधितम्। भारतामेरिका देशमन्तरा 2+2 इति मन्त्रिस्तरीय वार्ता समनुष्ठिता। अत्र नैके महत्वपूर्णाः विषयाः सविस्तरं परिचर्चिताः। नैकानि सन्धिपत्राणि चापि हस्ताक्षरैः प्रमाणितानि। रक्षामन्त्री राजनाथ सिंहः समबोधयत् सेनाध्यक्षाणां सम्मेलनं प्रोक्तं प्रशासनमस्ति प्रतिबद्धं सेनायाः सर्वसम्भव साहाय्यार्थं। विपरीत परिस्थितावपि सुदृढं युध्यति सेना। अतोऽपि दृढयितुं न कथमपि शैथिल्यापादनम्। सद्यस्तन समाह्वानपरासु परिस्थितिषु प्रदर्शितायाः सेनायाः शौर्ये देशोऽस्ति गौरवान्वितः। कोरोना महामार्याः नियमनाय भारतस्य अनारतं संघर्षः। देशे सक्रिय प्रकरणेषु अनुदिनम् अपचितिः। सक्रिय प्रकरणानां प्रतिशतता प्रायः 8 परिमिता। आरोग्यम् अवाप्तवतां मितिः समेध्य 90.85 मिता। मृत्युमानेऽपि अपचितिः। मृत्युप्रतिशतता साम्प्रतं 1.50 परिमिता विद्यते। संयुक्त राज्यामेरिकायां निर्वाचनानि प्रचलन्ति। आगामिने नवम्बरमासिके 3 दिनाङ्के मतदानानि भवितारः। केन्द्रशासिते प्रदेशे जम्मूकश्मीरे साम्प्रतं प्रदेशेतर भारतवास्तव्यानां कृते समारब्धा भूमिक्रयण व्यवस्था। प्रदेशे भूमिक्रयणाय नास्त्यावश्यकं जम्मूकश्मीरस्य जन्म प्रमाणपत्रम्। इदानीम् औत्सुक्यं मे ज्ञान विज्ञान प्रभागं प्रतिनेतुमिच्छति। अस्मिन् क्रमे अद्य अस्माभिः सार्धं वर्तते संस्कृत सेवाव्रती संस्कृत मनीषी संस्कृत संवर्धन प्रतिष्ठानस्य निदेशकः आचार्यः चाँदकिरण सलूजावर्यः। अमुना समम् अस्माकं सहयोगिना सुनील जोशीवर्येण साधितं साक्षात्कारं कर्णगोचरीक्रियताम्। सुस्वागतं मान्यवरेण्याय श्री चाँदकिरण सलूजावर्याय। भवतः कृते धन्यवादः। सलूजा महोदय, भवान् संस्कृत संवर्धन प्रतिष्ठानस्य निदेशको वर्तते। प्रतिष्ठानस्य जनव्यापी संस्कृत प्रचारपराः क्रियाकलापाः प्रतिपाद्यन्तां कृपया। संस्कृत संवर्धन प्रतिष्ठानस्य मुख्यं कार्यं शास्त्राणि यानि सन्ति तेषां शास्त्राणां स्वाध्यायं कर्तुं जनः समर्थः भवेयुः इति लक्ष्यं तत्र वर्तते। पुनश्च अन्यत् प्रमुखं लक्ष्यं तत्र वर्तते शिक्षकाणां सिद्धता। तदधिकृत्य कथं पाठः पाठनीयः इति विचिन्त्य वयं ट्यूटोरियल्स् अनुशिक्षणम् इति निर्मितवन्तः। किं विज्ञानस्य भाषा तादृशी एव भवति यथा साहित्यस्य भवति? विज्ञाने अपि किं रसायनशास्त्रस्य सा एव भाषा यथा भौतशास्त्रस्य अस्ति, गणितस्य अस्ति? ते आधुनिक विषयाः सन्ति अतएव जनाः प्रायः तद् अवगच्छन्ति। परन्तु यदा संस्कृतम् अपि एवमेव सर्वेषां विषयाणां कृते भाषारूपेण प्रयुक्ता भवति स्म, तस्मिन् काले ते सहजरूपेण कुर्वन्ति स्म। परन्तु अद्य यदा कालः गतः अस्ति तदा भाषायाः स्वरूपमपि भिन्नम् अस्ति इति जनाः विस्मृतवन्तः। संस्कृत संवर्धन प्रतिष्ठान द्वारा तत् स्मृतम्। वयं किं कृतवन्तः? अर्थशास्त्रस्य भाषायाः स्वरूपं किं, पुनः जनाः कथं स्वयं पठितुं समर्थाः भवेयुः। एकः महत्वपूर्ण बिन्दुः तत्र वर्तते। प्रायः संस्कृतस्य विज्ञानम् अथवा समाज विज्ञानस्य ग्रन्थाः अपि सर्वे एते ग्रन्थाः मूलरूपेण श्लोकबद्धाः सन्ति। परन्तु यदा श्लोकाः आगच्छन्ति स्वाभाविकमस्ति छन्दः आगच्छति, पुनः अर्थस्य स्पष्टीकरणम्। तत्रापि अस्माकम् अवधानमस्ति संस्कृतेन एव अर्थस्य स्पष्टीकरणं भवेत्। तत्र वयं प्रारम्भिकस्तरे वेदान्तस्य भाषा, गीतायाः भाषा, योगस्य भाषा, एवमेव काव्यानामपि ग्रन्थाः तत्र सन्ति। आयुर्वेदस्य भाषा विशेषरूपेण वयं कृतवन्तः। कथम् एते ग्रन्थाः पाठनीयाः तत्रापि वयं भिन्नेषु महाविद्यालयेषु विश्वविद्यालयेषु तत्र वयं प्रशिक्षणमपि दत्तवन्तः। एवमेव अस्माकं कार्यं तत्र संस्कृत प्रतिष्ठानेन यत् कृतमस्ति वयं तत्र ऑनलाइन इति अपि कृतवन्तः। अधुना एक सुन्दर पुस्तकं शिक्षकाणां कृते आगमिष्यति।
शिक्षक संदर्शिका तत्र गतिविध्यात्मकं संस्कृत शिक्षणं भवेत् इत्यस्मिन् सन्दर्भे पुस्तकस्य एका विशिष्टा रचना कृता अस्ति। पुनः वयं मनोगतम् अस्माकं प्रधानमन्त्रिणा मन की बात इति सन्दर्भे यत् किञ्चित् उक्तवन्तः वयं संस्कृतेन प्रकाशनं करिष्यामः। सलूजावर्य, संस्कृतग्रन्थाः वैज्ञानिकाः परञ्च क्लिष्टाः, कथम् आधुनिकप्रसङ्गे ते उपयोगिनः सुफलाः च भवितुमर्हन्ति। जनाः इदं तु जानन्ति यत् प्राचीनकाले संस्कृतम् एव भाषा आसीत् सर्वेषां विषयाणां। जनाः इदमपि जानन्ति तस्मिन् काले अस्माकं शिक्षायाः उच्चस्तरः आसीत्। आम्, ते न पठितवन्तः इति कारणं तेषां प्रायः पाठ्यक्रमेषु न अस्ति। पुनः एका अन्या समस्या आगता आसीत्। प्रायः ते चिन्तयन्ति ये संस्कृतं पठन्ति स्नातकोत्तरं कुर्वन्ति ते एव एतान् ग्रन्थान् पठिष्यन्ति। एवं नास्ति। वयं तत्रैव कार्यं कृतवन्तः। योगस्य विषये सर्वे जानन्ति एव। ज्योतिषशास्त्रम् अधिकृत्य अपि जनाः प्रायः जानन्ति एव। एवमेव विधिशास्त्रमिति अधिकृत्य अपि जानन्ति एव। सामाजिक विषयान् वयम् अधिकं स्वीकृतवन्तः। पुनः भौतशास्त्रं, रसायनशास्त्रं, पुनः जीवविज्ञानमिति अधिकृत्य वयं किञ्चित् पश्चात् द्रक्ष्यामः। आम्, प्रयोगाः तत्र चलन्ति, विशेषतया गणितम् अधिकृत्य अस्माकं शोधात्मकं कार्यं प्रचलति। एवमेव सङ्गणकम् इति अधिकृत्य छन्दसा मेलनं कृत्वा कथं तस्य शक्तेः वर्धनं भवेत् इति अपि वयं तत्र कार्यं कुर्मः। वैशेषिकशास्त्रम् अधिकृत्य भौतशास्त्र सन्दर्भे वयं किञ्चित् कार्यं कृतवन्तः। पुस्तकस्य अपि निर्माणं कृतवन्तः। पुस्तकस्य ऑनलाइन उपलब्धिः अपि तत्र वर्तते। सलूजावर्य, भवद्भिः साकं समनुष्ठिता विचारसारभरिता वाणी आकाशवाण्याः संस्कृत साप्ताहिकी इति कार्यक्रम श्रोतॄणां कृते सुखदा भवतु। अस्य विशेष संवाद कृते भूरि धन्यवादाः। धन्यवादः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला आज करें, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे, चलो एक इरादा करते हैं, चलो कुछ वादा करते हैं, मास्क नहीं तो टोकेंगे, कोरोना को रोकेंगे। इदानीम् अग्रेसरामस्तावत् संस्कृतदर्शन प्रभागं प्रति, यत्र वार्ताः सम्पादनपरेण मम सहयोगिना नरेन्द्रसेमवालेन अधिविश्वं संस्कृतप्रचाराय विधीयमानं नानागतिविधिसन्दर्भख्यापकम् इदं संस्कृतमयं विवरणम् उपस्थाप्यते। उत्तरप्रदेशस्य मेरठनगरस्थे चौधरी चरणसिंह विश्वविद्यालयेन नवम्बर मासे 16 दिनाङ्कात् 22 दिनं यावत् 7 दिवसीयो व्याससमारोहः आयोजयिष्यते। चिन्मय विश्वविद्यापीठेन भारतीय ज्ञान परम्पराम् अथ च वैदिक पौराणिक ज्ञानं प्रसारयितुं नूतन प्रकल्पः प्रारप्स्यते। नवम्बर मासस्य 6 दिने प्रकल्पोद्घाटनं भविष्यति। एतदर्थं पञ्जीकरणस्य अन्तिमो दिवसो बुधवासरो विद्यते। प्रसारभारत्या दूरदर्शनवाहिन्याः संस्कृत एकांशे अनुबन्धाधारेण नियुक्तये विज्ञापनमेकं प्रसारितमस्ति, यस्मिन् वार्ताः सम्पादकद्वयस्य अथ च प्रवाचक वार्ताहरद्वयस्य रिक्तयोः वर्णिताः। आवेदनाय नवम्बर मासस्य 21 दिनाङ्कः अन्तिमो दिवसः विद्यते। उत्तराखण्डराज्ये प्रशासनेन झाम चतुष्टयमधिकृत्य वेद्यविद्यालय चतुष्टय स्थापनायाः योजना निर्मितास्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य पाठ्यक्रमे परिवर्तनाय विद्या परिषदोपवेशनं सद्यैव सम्पन्नम्। अस्मिन् उपवेशने नूतन राष्ट्रिय शिक्षा नीतेरनुगुणं पाठ्यक्रम संरचना मासत्रये कर्तव्या इत्यपि निर्णीतम्। सहृदयाः श्रोतारः, बालाः अस्माकं राष्ट्रस्य संस्कृतभाषायाश्च समुन्नायकाः। तेषाम् अभिव्यक्तिरपि संस्कृतकार्यक्रमे महत्त्वाधायिनी। अद्यतने बालमनोवल्लरीति भागे महाराष्ट्रस्य सांगलीतो वेदिकारायम् इत्यस्य बालाः सुमधुरगीतेन अस्मान् आह्लादयन्ति। विपण्यां चरे लभते किम् नवनवीनानि शाकानि
सुमधुरं चित्ताह्लादकं च बालगीतं श्रुत्वा मोमुद्यते मम मनः। अधुना एकं भारतं श्रेष्ठं भारतम् इत्याख्ये प्रभागे अद्य संस्कृत हिन्दी डोगरी चेति भाषात्रयीम् अवलम्ब्य ऋतुवर्णनाश्रितानि पञ्चवाक्यानि अस्मान् ज्ञापयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति एकस्मिन् वर्षे 6 ऋतवो भवन्ति। पहला वाक्य है एक साल में 6 ऋतुएं होती हैं। डोगरी में एक बरे च 6 ऋत्ता हुंदियान। द्वितीयं वाक्यमस्ति मासद्वये एकः ऋतुः प्रचलति। दूसरा वाक्य है 2 महीने तक एक ऋतु रहती है। डोगरी में 2 महीने तकर इक ऋतु होंदिये। तृतीयं वाक्यमस्ति आश्विन कार्तिक मासयोः शरद ऋतुः भवति। तीसरा वाक्य है आश्विन और कार्तिक मास में शरद ऋतु रहती है। डोगरी में अस्सु ते कतैले महीने च शरद ऋतु होंदिये। चतुर्थं वाक्यमस्ति कार्तिक मासस्य पूर्णिमा शरद पूर्णिमा कथ्यते। चौथा वाक्य है कार्तिक माह की पूर्णिमा को शरद पूर्णिमा कहते हैं। डोगरी में कत्तैले महीने दी पुण्यांगी सर्द पुण्यांग आख्खदेनम। पंचमं वाक्यमस्ति शरद पूर्णिमायां चंद्रमसः कान्तिः सर्वाधिका शीतला भवति। पांचवा वाक्य है शरद पूर्णिमा की रात चंद्रमा की किरणें सर्वाधिक शीतल रहती हैं। डोगरी में सर्द पुण्यादि रातिं चन्नेदि रिश्मा बद्दो बद्द शीतल होंदियान। मित्राणि अस्तु सम्प्रति आन्वीक्षिकी प्रभागं प्रति अग्रेसरामः। अत्र प्रभागे अस्मिन् सप्ताहावधौ इतिहासे घटितानाम् अविस्मरणीयानां घटनानाम् उल्लेखो विधीयते। अक्टूबर 25 क्रान्ति सद्भाव समर्थकस्य गणेश शंकर विद्यार्थिवर्यस्य जन्मदिवस अवर्तत। अक्टूबर 26 गोविन्द भक्तस्य सन्त नामदेवस्य जन्म अभवत्। अक्टूबर मासस्य 28 दिने स्वामी विवेकानन्दात् प्रभाविता भारतमातुः सेवानिरता भगिनी निवेदिता जन्म अलभत्। अक्टूबर 30 दिनांके परमाणु कार्यक्रम प्रणेतुः डॉ होमी भाभा इत्यस्य जन्मदिवसः आचर्यते। अक्टूबर मासस्य 31 दिने स्वतन्त्र भारतस्य प्रथमोप प्रधानमन्त्रिणः गृहमन्त्रिणश्च लौहपुरुषस्य सरदार वल्लभभाई पटेलस्य जन्मजयन्ती परिपाल्यते। प्रिय श्रोतारः, सम्प्रति समागतास्ति कार्यक्रमस्य अवसानवेला। कार्यक्रमस्य विस्ताराय परिष्काराय च भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। भवद्भिः कार्यक्रमसम्बद्धाः प्रतिस्पन्दाः अस्मभ्यं ईमेल माध्यमेन प्रेषयितुं शक्यन्ते। तदर्थम् अस्माकं ईमेल सङ्केतो वर्तते संस्कृतसाप्ताहिकी sanskrittaahikee@gmail.com इति। अग्रिमे सप्ताहे अस्मिन्नेव काले नूतनम् अङ्कम् आदाय पुनः उपस्थास्यामः। तावत्पर्यन्तं सर्वेभ्यः सादरम् अभिवादनम्।